अजामिलो नाम महीसुरपुरा चरन् विभो धर्मपदान् गृहाश्रमी गुरोर्गिरा काननमेत्य दृष्टवान् सुदृष्टशीलां कुलडामदाकुलाम्। अजामिलः नाम महीसुरः पुरा चरन् विभो धर्मपदान् गृहाश्रमी गुरोः गिरा काननम् एत्य दृष्टवान् सुदृष्टशीलां कुलडां मदाकुलाम्। स्वतः प्रशान्तोऽपि तदा हृदाशया स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनर्ददौ भवन्नाम युधे सुधेरदिम्। स्वतः प्रशान्तः अपि तद् आहृदाशयः तद् आहृदाशयः स्वधर्मम् उत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः ददौ भवन् नाम युधे सुधे रतिम्। समृत्युकाले यमराज किङ्करान् भयङ्करां स्त्रीनभिलक्षयन् विया पुरामना तुल्स्मृतिवासनाबलाद् जुहावनारायणनामकं सुदम्। सः मृत्युकाले यमराज किङ्करान् भयङ्करान् स्त्रीन् अभिलक्षयन् पिया पुरा मनाग् तुद् स्मृति वासनाबलाद् जुहाव नारायणनामकं सुदम्। दुराशयस्यापि तदास्य निर्गतत्वदीय नामाक्षरमात्रवैभवाद् पुरोऽभिपेदोर्भवदीय पार्षदा चतुर्भुजा पीतपटा मनोरमा। दुराशयस्य अपि तदास्य निर्गता त्वदीय नामाक्षरमात्रवैभवाद् पुरः अभिपेदुः भवदीय पार्षदाः चतुर्भुजाः पीतपटाः मनोरमाः। अमुं च सम्पाश्य विकर्षतो भटान् विमुञ्जदेत्यारुरुदुर्बलादमे निवारिदास्तेज भवज्जनैस्तदा तदीयपापं निखिलं न्यवेदयन्। अमुं च सम्पाश्य विकर्षतः भटान् विमुञ्चता इति आरुरुदुः बलाद् अमी निवारिदाः ते च भवज्जनैः तदा तदीय पापं निखिलं न्यवेदयन्। भवन्तु पापानि कथं तु निष्कृते कृते विभो दण्डनमस्ति पण्डिता न निष्कृति किं विदिता भवादृशामिति प्रभो त्वत्पुरुषा बभाषिरे। भवन्तु पापानि कथं तु निष्कृते कृते अपि भो दण्डनम् अस्ति पण्डिता न निष्कृतिः किं विदिता भवादृशाम् इति प्रभो त्वद् पुरुषाः बभाषिरे। श्रुतिस्मृतिभ्यां विहिताव्रतादय पुनन्ति पापं न लुनन्ति वासनाम्
अनन्दसेवादु निगृन्दति द्वयीमिति प्रभो त्वत्पुरुषा बभाषिरे। श्रुति स्मृतिभ्यां विहिताः व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम्। अनन्दसेवादु निगृन्दति द्वयीम् इति प्रभो त्वद् पुरुषा बभाषिरे। अनेन भो जन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृति कृता यदग्रहीनाम भयाकुलो हरेरिति प्रभो त्वत्पुरुषा बभाषिरे। अनेन भो जन्मसहस्रकोटिभिः कृतेषु पापेषु अपि निष्कृतिः कृता यद् अग्रहीत नाम भयाकुलः हरेः इति प्रभो त्वद् पुरुषा बभाषिरे। नृणाम बुद्ध्याभिमुकुन्दकीर्तनं दहत्यगौगान् महिमास्य तादृश यदाग्निरेदांसि यदौषधं गदानिधि प्रभो त्वत्पुरुषा बभाषिरे। नृणाम् अबुद्ध्या अभि मुकुन्दकीर्तनं दहति अगौगान् महिमा अस्य तादृशः यदा अग्निः एदांसि यदा औषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे। इदीरिदैर्याम्य बडैरभासृते भवद्भटानाञ्च गणे तिरोहिते भवल्स्मृतिं कञ्चन कालमाचरन् भवल्पदं प्राभिभवद्भटैरसौ। इति ईरिदैः याम्यबडैः अभासृते भवद्भटानां च गणे तिरोहिते भवत् स्मृतिं कञ्चन कालमाचरन् भवल्पदं प्राभिभवद् भटैः असौ। स्वकिङ्करावेदनशङ्कितो यमस्त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यानशिशिक्षदुच्चगै सदैव बाधालयनाद पाहि माम्। स्वकिङ्कर आवेदन शङ्कितः यमः त्वद् अङ्घ्रिभक्तेषु न गम्यताम् इति स्वकीयभृत्यान् अशिशिक्षद् उच्चकैः सह देव वाधालयनाद पाहि माम्।